रथेभ्यः कृल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेर्वाय च पशपतये च नमो नीलग्रीवाय च शशिकण्ठाय च नमः कवर्धिने च हस्तकेशाय च नमः सहस्राक्षाय च शतधन्मने च नमो गिरिजाय विविष्टाय च नमो मेरुष्टमाय च नमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आसवेदाय च नमः शीघ्राय च शीभ्याय च नमो ऊर्ण्याय च वसुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमः मध्यमाय च पगल्भाय च नमो दघन्याय च भद्रजाय च नमः सौभ्याय च प्रदर्जाय च नमो जाम्याय च क्षेम्याय च नमः वर्जाय च कल्याय च नमः श्लोक्याय च वसावने च कवचने च नमः सुधासुरहेनाय च नमो दन्तभ्याय च हरण्याय च नमो दृष्टवे च परवृथाय च नमः नमः काट्याय नीप्याय च नमः सूद्याय सरस्याय च नमः नाद्याय च वेहन्ताय च नमः कूप्याय च वृक्षाय च नमः वृक्षाय च वृक्षाय च नमः मेघ्याय च विद्याय च नमः युध्याय च अप्याय च नमः वाद्याय च रेप्याय च नमः वास्तव्याय च वास्तवाय च ओम नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय वेद आयतनवान् भवति मंत्रपुष्पं समर्पयामि रुद्राक्षं मन्निहस्तं मुडवरि सहितं भस्मोद्धूडिताङ्गम् उल्लासं ओम कारं मे कैलासनाथं सकलसुरगुरुं श्रीदक्षिणा मूर्तिदेवामाजमह्यं कामेश्वरो वे श्रवणादधातो हृदयराज वे श्रवणाद महाराजा जनः गुरवे सर्वलोकानां विषये भवरोगिणां हृदये सर्वविद्यानां श्री दक्षिणा मूर्तये नमः दक्षिणामूर्ति स्वामी तिरुवडिगै पोट्टी पोट्टी दक्षिणामूर्ति स्वामी तिरुवडिगै पोट्टी पोट्टी योग
தட்சிணாமூர்த்தி சுவாமி திருவடிகள் போற்றி போற்றி. ராகம் டிவி யூடியூப் பக்கத்தை சப்ஸ்கிரைப் செய்யுங்கள்.